नमस्काराः सुहृदः। सिद्धान्तकौमुद्याः द्वादिप्रकरणपाठे अद्य चतुष्पञ्चाशदधिकशततमः पाठः प्रवर्तते। इदानीं विगते पाठे कम धातुं यावत् पाठः जातः स्मर्यते? द्रिभये द्रिभये इति धातुं यावत् पाठः संजातः। अद्य नृनये इत्यारभ्य पाठः वक्तव्यः श्रोतव्यश्च। घटादिगणे पठ्यते नृनये। अत्र नृ धातोः यः पाठः स अपूर्वो नास्ति। अयं धातुः अपूर्वो नास्ति, अपितु अग्रे क्रियादिगणे आगमिष्यति नृनये इति धातुः। तत्र यः स्नाविकरणः धातुरस्ति तस्यैव अत्र भवाद्यन्तर्गते घटादिगणे मित्वार्थम् अनुवादः कृतः। अतः अयं धातुः शब्दविकरणो नास्ति। मूलधातोः अणिजन्तस्य अत्र रूपाणि लडादिषु लकारेषु न भविष्यन्ति। लडादिषु मूलधातोः रूपाणि तत्रैव क्रियादिगणे वक्ष्यन्ते। अत्र केवलं मित्वफलं द्रष्टव्यम्। हेतुमति च इति सूत्रेण प्रेरणायां णिचि प्रत्यये कृते णिचि उपधायाः अत्र उपधा नास्ति। अत्र धातु अन्त्यः वर्णः ऋकारः अस्ति। तस्य अचोयिणीति इति वृद्धौ रपरत्वे नार इति जाते घटादिपाठेन मित्वात् मितां ह्रस्वः इति उपधायाः आकारस्य ह्रस्वे नरि इति णिजन्तो धातुर्भवति। तस्य लडादिषु नरयति इत्यादि रूपाणि भवन्ति। तदेव उक्तं क्रियादिषु पठिष्यमाणस्य अनुवादः अयं धातु न तु अपूर्वः। नये अर्थे एव भवति मित्वम्। नये अर्थे तु रूपं भवति नरयति। नौ उपधारस्वे नरयति इति रूपम्। नयात् अन्यत्र अन्यस्मिन् अर्थे नयः नयनं नयन भिन्ने अर्थे धातूनाम् अनेकार्थत्वात् अन्येपि अर्थाः भवितुम् अर्हन्ति। तत्र यदि प्रयुज्यते तर्हि तत्र मित्वाभावात् उपधाह्रस्वो न भवति। अतः नारयति इति रूपं भवति। एवं च रूपभेदः। नये अर्थे णौ नरयति, नय भिन्ने अर्थे णौ नारयति। अन्यानि रूपाणि तु तत्रैव क्रियादिगणे वक्ष्यन्ते। अग्रे अस्ति श्रापाके। अयमपि अनुवाद एव। श्राधातुः अग्रे अदादिगणे पठिष्यते। श्रापाके तत्रापि प्राके पाके अर्थे वर्तते। किंच भ्वादिगणे अपि अग्रे श्रैपाके इति एजन्तो धातुः पठितः। तस्य एजन्तस्यापि अशिति विषये आत्वं भवति। आदे च उपदेशे शिति इति सूत्रेण आत्वे कृते तस्यापि श्रै इत्यस्य श्रा इति रूपं भवति। अत्र कस्य अनुकरणम् अस्ति? आदादिकस्य श्रापाके इत्यस्य अथवा
भौवादिकस्य श्रैपाके इत्यस्मिन् संशये अथवा अस्यां जिज्ञासायां ग्रंथकारः वदति किम श्रै इति कृतात्वस्य श्रा इति आदादिकस्य च सामान्येन अनुकरणम्। अत्र श्रापाके इति यदनुकरणम् अस्ति सः धातुः द्वयोः अपि अग्रे पठिष्यमाणयोः धातुओः अनुवादरूपेण अस्ति। आदादिकस्यापि अनुवादः अस्ति किंच भौवादिकस्य श्रै इत्यस्यापि कृतात्वस्य श्रै इत्यस्य एचः ऐकारस्य आदेच उपदेशे शिति इति आत्वे कृते श्रा इति रूपं भवति तस्यापि अनुकरणमिदम्। द्वयोः अपि धातुओः इदम् अनुकरणम् अस्ति, अयम् अनुवादः अस्ति। तत्र प्रश्नो भवितुम् अर्हति अदादौ तु श्रा इति प्रतिपदोक्तः परन्तु भ्वादौ श्रा इति आचार्येण कंठतः नोक्तः किन्तु आत्वविधायकेन सूत्रेण आत्वे कृते लक्षण निष्पन्नं रूपं भवति श्रा इति एतत्तु लाक्षणिकम्। अतः यत्र लाक्षणिकस्यापि प्रतिपदोक्तस्यापि उभयोर्ग्रहणं प्राप्तं स्यात् तत्र प्रतिपदोक्तस्यैव ग्रहणं कर्तव्यम् इत्येषा परिभाषा वर्तते। लक्षण प्रतिपदोक्तयोः प्रतिपदोक्तस्यैव ग्रहणम्। तर्हि तया परिभाषया प्रतिपदोक्तः यः आदादिकः श्रापाके तस्यैव अत्र अनुवादः भवितुम् अर्हति, न तु भौवादिकस्य श्रैपाके इत्यस्य, यतो हि स लाक्षणिकः इत्याशंका स्यात्। अतस्तत्समाधानार्थम् उक्तम् यथा लक्षण प्रतिपदोक्त परिभाषा वर्तते तया परिभाषया आदादिकस्य ग्रहणं भवति तथैव एका अन्यापि परिभाषा वर्तते सा का लुग् विकरणयोरलुग् यत्र लुग् विकरणस्य अदादौ लुक् भवति शपः अदादिगण पठितो यो धातुः स लुग् विकरणः। अन्येषु गणेषु लुक् न भवति यथा भ्वादौ शपो लुक् न भवति, विवादौ शनः लुक् न भवति, ज्योत्यादौ अपि अदर्शनं भवति लोपो भवति किन्तु लुक् शब्देन न भवति, श्लू शब्देन भवति। यत्र लुग् विकरणस्यापि ग्रहणं प्राप्तम् अलुग् विकरणस्यापि ग्रहणं प्राप्तम् अर्थात आदादिकस्यापि धातोः ग्रहणं प्राप्तम् आदादिक भिन्नस्यापि अन्यगणपठितस्यापि ग्रहणं प्राप्तम् तत्र कस्य ग्रहणं कर्तव्यम् परिभाषा वदति अलुग् विकरणस्य ग्रहणं कर्तव्यम्। लुग् विकरणयोरलुग् विकरणस्य अनया परिभाषया अलुग् विकरणः यः भौवादिकः धातुः स यद्यपि प्रतिपदोक्तो नास्ति लाक्षणिकः अस्ति तथापि अनया परिभाषया लुग् विकरणयोरलुग् विकरणस्य इत्यनया तस्य ग्रहणं भवति। एवं प्रकारेण एकया परिभाषया भौवादिकस्य अन्यया परिभाषया आदादिकस्य तथा च द्वयोरपि धातोः ग्रहणम् अत्र भवति, द्वयोरपि अयम् अनुवादः अस्ति इति सिद्ध्यति। स्पष्टीकृतम् आचार्येण श्रै इति कृतात्वस्यापि भौवादिकस्य ग्रहणं श्रा इति आदादिकस्य च प्रतिपदोक्तस्यापि ग्रहणं सामान्य रूपेण द्वयोरपि इदम् अनुकरणम् अस्ति। तत्र प्रमाणं परिभाषे द्वे वर्तेते
लुग्विकरण लुग्विकरणयोर लुग्विकरणस्य इत्यनया परिभाषया भौवादिकस्य श्रयि इत्यस्य लक्षण प्रतिपदोक्तयोः प्रतिपदोक्तस्य इत्यनया परिभाषया आदादिकस्य श्रा इत्यस्यापि ग्रहणं भवति इति परिभाषाभ्याम्। एवं च पाके अर्थे श्रा धातुः मित भवति अणौ परे उपधा ह्रस्वो भवति मितां ह्रस्वः इत्यनेन। बहुवादिको वा स्यात् श्रै धातुः तस्यापि आदे च उपदेशेषिति इति आत्वे अणौ श्रा इ अर्ति ह्री ब्ली कुनु अर्ति ह्री ब्ली री क्नुई क्षमाई यातांग पुंग णौ अनेन सूत्रेण णौ परतः आदन्तस्य धातोः पुगागमो भवति। पुकः कित्वात् अन्त्यावयवो भवति अनुबन्धलोपे पकारः अवशिष्यते तर्हि रूपं भवति श्रापि सम्मेलने श्रापि। अत्र धातोः मित्वात् अणौ परतः यः श्राप इति शब्दः तस्य यः उपधाभूतः आकारः तस्य ह्रस्वादेशो भवति तर्हि श्रपयति इति रूपं भवति। ण्यन्तस्य लटि लकारे श्रपयति इति प्रयोगो भवति। इदं घटादिगणे पाठस्य फलम् अत्र अनुवादस्य फलम्। किन्तु पाके एव भवति मित्वं तत्रैव ह्रस्वः अतएव पाके भवति श्रपयति। श्रपयति इत्यस्य अर्थः विक्लेदयति पाचयति। पाकेन विक्लेदः जायते ओदनं पचति अर्थात विक्लेदयति तथैव श्रपयति इत्यस्य अर्थः विक्लेदयति। विक्लिप्तिः जायते पाकेन तण्डुले विक्लिप्तिः जायते पाकानन्तरं तण्डुलस्य ओदनः इति संज्ञा भवति। अस्माभिस्तु पक्वः यः ओदनः सोऽपि लोके व्यवहारे तण्डुल शब्देन उच्यते व्यक्तीयते। भात इति नोच्यते चावल इति उच्यते। पाकात् अन्यत्र श्रापयति। यदि पाकः अर्थः नास्ति भिन्नः अर्थः अस्ति तर्हि मित्वं न भवति। मित्व प्रयुक्तं ह्रस्वादेश कार्यं न भवति अतः श्रापयति इत्येव रूपं भवति। श्रापयति इत्यस्य अर्थः कः उच्यते स्वेदयति। स्वेदं जनयति घामम् उत्पादयति घर्मम् उत्पादयति। घामस्य कृते संस्कृते शब्दः अस्ति घर्म। घर्मार्थं सुशीतल जलैः शमयति। अस्य लदादिषु लकारेषु अण्यन्तस्य मूलधातोः रूपाणि तु तत्रैव अग्रे भ्वादौ अपि श्रैपाके इति पाठस्थले अदादौ अपि श्रापाके इति पाठस्थले वक्ष्यन्ते। अत्र तु केवलं मित्तुफलं दर्शनीयम् अस्ति। अग्रे धातुरस्ति मारण तोषण निशामनेषु ज्ञा। ज्ञा धातुः अग्रे पठिष्यते क्रियादौ ज्ञा अवबोधने जानाति। अत्र तस्यैव अनुवादः अस्ति मित्वार्थं। तच्च मित्वं केषु अर्थेषु भवति उच्यते मारणे अर्थे तोषणे अर्थे निशामने च अर्थे त्रिषु अर्थेषु मित्वं भवति अन्येषु अर्थेषु न भवति। अत्र निशामन शब्दस्य अर्थे मतभेदाः सन्ति। तं भेदम् अग्रे ग्रन्थकारः स्वयं वक्ष्यति। कः भेदः? निशामनं
चाक्षुषा ज्ञानम इति माधव। चक्षुरिन्द्रियजन्यम यद ज्ञानम रूप विषयकम ज्ञानम चक्षुषा रूपस्य ज्ञानम भवति तस् ज्ञानम निशामनम इत्युच्यते। एतादृशी व्याख्या वर्तते आचार्यस्य माधवस्य निशामनम चाक्षुष ज्ञानम। तैस्तैः इंद्रियैः तानि तानि ज्ञानानि भवन्ति। चक्षुषा चाक्षुषं ज्ञानं भवति तथैव श्रवणेन श्रावणं ज्ञानं भवति। रसनया रासनं ज्ञानं भवति। त्वगिन्द्रियेण त्वाचं ज्ञानं भवति। नासिकया घ्राणेन्द्रियेण घ्राणजं ज्ञानं भवति। अत्र निशामन शब्दस्य ज्ञान विशेषे चाक्षुष ज्ञाने एव प्रयोगः इति माधवाचार्यस्य मतम् अस्ति। एकं मतम्। अन्ये आचार्याः कथयन्ति नहीं नहीं ज्ञापन मात्रम्, न केवलम् एकेन्द्रियजन्यं ज्ञानम् अपितु सामान्य रूपेण ज्ञानम् अत्र ग्राह्यम्। ज्ञानं ज्ञापनम् येन केनापि इन्द्रियेण भवतु तत् सर्वं ज्ञानम्। तत् सर्वस्य ज्ञानस्य प्रेरकीभूतं यत् ज्ञानं तज् ज्ञापनम्। ज्ञानं भवति ज्ञानं कारयति। ज्ञानं यत् कार्यते तद् भवति ज्ञापनम्। कश्चित् जानाति अन्यः कश्चित् तं जानन्तं प्रेरयति इति ज्ञापयति तद् भवति ज्ञापनम्। तो ज्ञापन मात्रम अत्र अथवा ज्ञान मात्रम अत्र निशामन शब्दस्य अर्थः। निशामय तदुत्पत्तिं स्मर्यते। निशामय तदुत्पत्तिं विस्तराद् गदतो मम न स्मर्यते। दुर्गा सप्तशती निशामय कोऽर्थः तस्य निशामय शृणु तत्र श्रावणं ज्ञानम् अस्ति। निशामनं ज्ञानमात्रं भवति अथवा ज्ञापनमात्रं भवति न केवलं चाक्षुषं ज्ञानम् इति अन्ये आचार्याः वदन्ति। पक्षद्वयं जातम्। एकं चाक्षुषज्ञानम् अपरं ज्ञानमात्रम् अथवा ज्ञापनमात्रम्। तृतीयः अपि पक्षः वर्तते। सः कः निशानेषु इति पाठान्तरं पाठभेदः वर्तते। अत्र निशामनं पाठः अस्ति अन्यत्र क्वचित् निशानम् इति पाठः अस्ति। तत्र तु पाठभेदात् शब्दभेदात् एव अर्थभेदः। अत्र तु एकस्य शब्दस्य अर्थद्वयं मतभेदेन तस्मिन् पाठे शब्दभेदात् अर्थभेदः। निशानं यदि पठ्यते तर्हि निशानम् इत्यस्य अर्थः कः भवति? उच्यते निशानं तीक्ष्णीकरणम्। तीक्ष्णीक्रियते अतीक्ष्णः तीक्ष्णः क्रियते इति तीक्ष्णीक्रियते। धार चढ़ाया जाता है तलवार चाकू आदि पर तीक्ष्ण किया जाता है, वही हुआ तीक्ष्णीकरणम तदेव निशानम। तो एवं च त्रयः अर्थाः संजाताः अत्र। द्वौ अर्थौ निशामन शब्दस्य एकः अर्थः पाठभेदे निशान शब्दस्य। मारणं तोषणं अनयोः पदयोस्तु अर्थः प्रसिद्धः एव। मारणस्य अर्थः सुप्रसिद्धः। तोषणः संतोषणं तोषणं संतोषणं तोषः संतोषः। एतेषु अर्थेषु ज्ञा धातुः यो धातुः क्रियादौ
अवबोधने अर्थे पठिष्यते स्नाविकरणः अस्ति तस्यैव धातोः अत्र मित्वार्थम येषु अर्थेषु मित्वविधानार्थम अनुवादः अयम् अस्ति न तु अयम् अपूर्वः धातुरस्ति अतः अयं ज्ञा धातुः शब विकरणो नास्ति। अत्र ज्ञा धातोः जाति जातः जानति इति रूपाणि न भवन्ति। जानाति इत्यादीनि रूपाणि तत्रैव क्रियादौ वक्ष्यन्ते। एषु एव अर्थेषु जानातिर्मित् जानाति ही इति उक्तम्। जानाति ही अर्थात क्रियादिगण पठितः यः ज्ञान धातुः स एव अयं धातुः तस्यैव अनुवादः स्वयं धातुः एषु एव अर्थेषु मित् भवति नान्येषु अर्थेषु इति अर्थ विशेषे मित्वार्थम् अत्र अनुवादः अस्ति। ज्ञप मिच्छ इति चुरादौ क्रियादौ तु ज्ञा धातुः अस्ति चुरादौ ज्ञप धातुः अपि अस्ति सोपि तत्र मित् उक्तः अस्ति ज्ञप मिच्छ धातुपाठे एव ज्ञप धातुः वर्तते स धातुः मित् अपि भवति। तस्य धातोः अर्थः कः भवति यह चुरादौ अस्ति ज्ञप धातुः उच्यते ज्ञापनम मारणादिकं च तस्य अर्थः तस्यापि धातोः मारणादिकम् अर्थः मारणं तोषणं निशामनं च तस्यापि ज्ञप धातोः अर्थः किंच ज्ञापनम् अपि अर्थः यथा अत्र अन्येषाम् आचार्याणां मतेन निशामन शब्दस्य अर्थः ज्ञापन मात्रम् इति उक्तम् तथैव चौरादिकस्य ज्ञप धातोः अपि ज्ञापनम् अर्थः किंच मारणादिकानि अपि अर्थ विशेष रूपेण तत्र उक्तानि सन्ति तदेव बोधयति ज्ञापनं मारणादिकं च तस्य चौरादिकस्य ज्ञप धातोः अर्थः। एवं च मारणे अर्थे संज्ञापयति इति प्रयोगो भवति पशुं संज्ञापयति मारणे अर्थे संपूर्वकस्यैव प्रयोगो भवति इति आचार्याः व्याख्याकाराः वदन्ति न केवलस्य अन्येषु अर्थेषु केवलस्यापि प्रयोगो भवति। मारणे अर्थे पशुं संज्ञापयति तोषणे अर्थे हरिं ज्ञापयति ज्ञापयति तोषयति स्तुत्यादिभिः प्रसादयति अनुकूलयति। अन्य अर्थ कः निशामनम निशामनम चाक्षुषम ज्ञानम माधव मते तर्हि रूपम ज्ञापयति दर्शयति दर्शनम चाक्षुषम ज्ञानम किं भवति दर्शनम रूपम ज्ञापयति अर्थात दर्शयति एवं तेषु अर्थेषु प्रयोगः संजातः। अत्र प्रश्नः उपस्थाप्यते कथं विज्ञापना भर्तृषु सिद्धिमेति इति। अत्र विज्ञापना इति शब्द प्रयोगः कथं कृतः अत्र ह्रस्वः कथं न जातः अत्रापि ज्ञानमात्रम् अर्थः अस्ति ज्ञापनमात्रम् अर्थः अस्ति तर्हि अन्येषाम् आचार्याणां यत् मतं ज्ञापनमात्रं निशामनं तदनुसारम् अत्र ज्ञापने मित्वात् उपधाह्रस्वेन भवितव्यं किं कः प्रयोगः स्यात् विज्ञापना इति प्रयोगः कथं तथैव तस् ज्ञापयति आचार्यः इति च महाभाष्ये स्थाने स्थाने तेषु सूत्रेषु इदं वाक्यम् आगच्छति आचार्येण अस्मिन् सूत्रे एतद् ग्रहणं कृतं तस् ज्ञापयति आचार्यः ज्ञापनार्थं कृतं तत्रापि ज्ञापयति इति प्रयोगः अस्ति तत्स्थाने केन प्रयोगेन भवितव्यं ज्ञापयति इति प्रयोगेन यतोहि ज्ञाने अर्थे मित्वात् ह्रस्वः स्यात् इति प्रश्नः अस्ति तस्य समाधानम् अपि कृतं शृणु
उत्तरम शृणु किमुत्तरम माधव मते अचाक्षुष ज्ञाने मित्वाभावात् प्रथमं तु समाधानम् इदं यत् माधव मते निशामनं नाम केवलं चाक्षुषं ज्ञानं अत्र चाक्षुषं ज्ञानं नास्ति अतः अत्र मित्वं न भवति मित्वाभावे ह्रस्वोऽपि न भवति। तो माधव मते अचाक्षुष ज्ञानस्य सत्वात् मित्वं न भवति मित्वाभावात् ह्रस्वो न भवति। किंतु अन्ये आचार्याः वदन्ति ज्ञापन मात्रे मित्वं भवति इति तेषां मते तु स्यादेव तत्र उच्यते ज्ञापन मात्रे मित्वम् इति मते तु ज्ञान योगे इति चौरादिकस्य तेषां मते अपि अयं प्रयोगः ज्ञापयति इति भवितुम् अर्हति। कथं भवितुम् अर्हति? चुरादिगणे धातुरस्ति ज्ञा नियोगे यद्यपि तत्र नियोगे अर्थे उक्तः अस्ति किंतु धातूनाम् अनेकार्थत्वात् नियोगार्थकस्यापि तस्य ज्ञा धातोः प्रयोगः ज्ञापने अर्थे भवितुम् अर्हति। अतः तस्य स्वार्थिकण्यन्तस्य ज्ञानयोगे इति धातोः ज्ञापयति इति रूपं भवति तत्र ह्रस्व न भवति। चुरादौ तु स्वार्थिके णिचि केवलं पंचधातवः एव मिताः सन्ति नान्ये मितो हेतौ इत्यनेन उक्तं ज्ञपादि पंच व्यतिरिक्ताः स्वार्थिक निजन्ताः मित संज्ञकाः न भवन्ति अतः ज्ञान योगे मित नास्ति तस्य णौ पुकी ज्ञापयति इति रूपं भवति। ज्ञान योगे इति चौरादिकस्य धातूनाम् अनेकार्थत्वात् स्वनियोगार्थकः अस्ति अत्र तु ज्ञापनम् अर्थः अस्ति कथं भवितुम् अर्हति? उक्तं समाधानं धातवः अनेकार्थाः भवन्ति। निशानेषु इति पठतां हरदत्तादीनां मते तु ये हरदत्तादयः आचार्याः मारण तोषण निशानेषु इति पठन्ति तेषां मते तु प्रश्न एव नास्ति यतोहि ज्ञापने अर्थे मित्वं नास्ति अपितु निशाने तीक्ष्णीकरणे अर्थे मित्वम् अस्ति अतः ज्ञापने अर्थे तु मित्वाभावात् ह्रस्वो न भवति ज्ञापयति विज्ञापयति इत्येव रूपं भवति। हरदत्तादीनां मते तु न कापि अनुपत्तिः शङ्कैव नास्ति। एवं च ज्ञाधातु विषयकः यः वक्तव्यः सः पूर्णतां यातः। इदानीम् अग्रे कंपने चलि इत्यारभ्य अग्रिमे पाठे वक्ष्यते। अयं पाठः अत्रैव पूर्णतां यातु। ओम शान्ति शान्ति।